विघ्नोपशान्तये शुद्धहृदभक्ताक्षपरिसज्जापरिष्यितम् विघ्नं निघ्नं च ददतं विश्वक्षेणं समाक्षये गोविंद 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 अद्य श्री भगवतो महापुरुषस्य आद्य ब्रह्मणा विजय प्राप्ते श्वेतवर्हाकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भक्तवर्षे भक्तखण्डे मेरोः अश्विन्नवर्तमाने व्यवहारके चान्द्रमानेन प्रभवादि सत्यसंवत्सराणां मध्ये श्रीक्रोधी राम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे कृष्णपक्षे सप्तपञ्चम्यायां वासरस्तु मंगलवासरस्तायां शुभनक्षत्र शुभयोग शुभकरण अश्विनी नक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां श्याम शुभदिदौ श्री भगवताज्ञाया भगवत्कैंकर्य रूपम् श्रीमन्नारायण प्रेक्षतम भोगश्रीनिवास समेत श्री पद्मावती दिव्य श्री चरणारविंदयोः राजराष्ट्र अवृज्यर्थम लोकक्षेमावृज्यर्थम सर्वेषां महाजनानां क्षेमस्यैरवेद विजयारोग्याष्ट ऐश्वर्यावृज्यर्थम धर्मार्थकाममोक्ष चतुर्विलफलपुरुषार्थसिद्ध्यर्थम इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छिताफलपूर्णफलसिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्री चरणारविन्दयोः प्रातःकाल कल्याणोत्सवांग आचार्यमुखेन कारयिष्ये। हरिः ओम्।
अग्ने कृत्वा कृतगुण्डणयुक्ते पवित्रमर्चिषि अग्निविदितमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन चायतं ब्रह्म पुनीमहे वैश्वदेवी प्रतिदेव्यागातो यस्य भुक्तिस्तनवो वीतपृष्ठाः तया वदन्तस्य धर्माद्येषु वयज्ञस्यामपतयोर्हिणां वैश्वानरो रत्नभिर्मा पुनातु वातप्राणेन शिरोपजो भूः द्यावा पृथिवीपै सापयोभिर्तावरे यज्ञे महापुनीतां बृहद्भिः सवितस्तुभिः वरजिष्ठैर्देवमन्वभिः यज्ञे दक्षैः पुनः हिमान देवा पुनदाय नापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणायतं ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषिभिः साम्भृत् अगण्डसं सर्वगं सपोतमस्नाति स्वधीतं वा धरिस्वना पावमानीर्य अध्येते ऋषिभिः सम्भृत् अगण्डसं तस्मै सरस्वतीदहे क्षीरकं सर्पिर्मधुदकं पावमानी स्वस्त्येनैः दुगाहिपयस्वतीः ऋषिभिः सम्भृतोऽर्थः ब्राह्मणे प्रमृतकं हितं पावमानीर्तिचन्द्रः इमल्लोकमधो अमुङ्गामान् समर्थेन्द्रः देवैर्देवैः समाभृताः पावमाने स्वस्त्येनैः सुदुघाहि घृतश्चितः ऋषिभिः सम्भृतोऽर्थः ब्राह्मणे प्रमृतकं हितम् येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यपुनन्तु माम् प्राजापत्यं पवित्रं चतोऽध्यापकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुरी महेन्द्रस्सुनेति सह मा पुनातु सोमस्वस्त्यावरुणः समीक्ष्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदः मूर्जयन्त्या पुनातु भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं जिज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तुनः स्वस्तिर्मारुडेभ्यः ऊर्ध्वञ्जिगादिभिर्जन्नोऽस्तु द्विपदे सिञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओं तन्नो देवीर्भिष्टाय आपो भवन्तु पीतये संजोरभिश्रावन्तु नः। ॐ अग्निर्नः शत्रून् प्रत्येतु विद्वान् प्रातिदहन्नभिजस्तिमरातिं सचेनां मोहयतु परेषां दरहस्तां गणवज्जातवेदाः यूयं ग्रामारत ईदृशे स्थाभिप्रेतामृतसहस्रम् अमी मृडन्वसापो नाथिता इमे अग्निर्त्येषां दोतप्रत्येतो विद्वान् अमित्रसेनां मघवन्नस्मान् क्षत्रो यतिमभि युवन्तानिन्द्रवृत्रहन्नग्निश्चादः तं प्रति प्रसूत इन्द्रप्रवता हरिभ्यां प्रदे वज्रप्रमृणन्ने एतशत्रून् जहि प्रतीचो अनोजपरा आचो विश्वक्सत्यङ्ग्रोणिः चित्तमेषाम् इन्द्रसेनां मोहयामित्राणाम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् इन्द्रसेनां मोहयतु मरुतो अग्निन्त्वजासा चक्षुं शग्निरादत्तां पुनारेतु पराजिताम् अग्निर्नो दोतप्रत्येतो विद्वान् प्रातिदहन्नभिषस्तिमरातिं सचित्तानि मोहयतु परेषां निरहस्तां गणवज्जातवेदाः अयमग्निरामो महद्यानि चित्तानि वो हृदि विवोधमत्वोकासप्रवोधमत सर्वताः इन्द्राचित्तानि मोहयन्नर्वाङ्गाकूत्याजराम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् इन्द्रस्येनां मोहयतु इन्द्रस्येन व्याकूतय इन्द्राचित्तानि मोहयन्नर्वाङ्गाकूत्याजराम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् व्याकूतय एषामिताथो चित्तानि मुह्यताम् अधो यदद्येषां हृदितदेषां परिनिर्जाहि अमीषां चित्तानि प्रतिमोहयन्ति ग्रहाणाङ्गान्यपवे परेः अभिप्रेह निर्दाह हृत्सुशोकैर्ग्राह्यामित्रां तमसा विद्यशत्रून् असौ यासेना भरतपरेषामस्मानेत्यभ्यो जासा स्पर्धामानां तां विद्यतमतापो हृदयेन यथेषा मण्डो अण्डन्न जानात् अतिकृतत्सपायः भूवदग्ने व्याजस्वरो दासीवरुचि इञ्जन्तु त्वामृतो विस्तवे एतस आमुन्नाय नमादा रातः ऊयं
दूरे चत्सन्तामरुषा स इन्द्रमात्स्या आवयन्त सख्याय विप्रम् यद्गायत्रीं बृहतीमर्कमस्मे सौत्रामण्ड्यादधृषन्त देवाः अभ्यस्त्वा राजा वरुणोऽक्वेत सोमस्त्वाक्वेत पर्वातेभ्यः इन्द्रस्त्वाक्वेत विद्भ्य आभ्यस्येनो भूत्वा विस आपातेमाः श्येनो हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारुद्धं चरन्तम् अश्विना पन्थां कृणुतां सुगन्ता इमं सा जाता अभिसंवीसध्वं तत्त्वा प्रतिजना प्रतिमित्रा आवृषताम् इन्द्राग्नि विश्वे देवास्ते विशिक्षेमामदीधरन् यस्ते हवं विवदत्स जातो यश्च निश्याः अपाञ्चमिन्द्रतं कृत्वा थेममिहावागमयाम् आत्वा आगन्ध्राष्टं तः वर्चसो देहि प्राङ्विशाम्पतिरेकराट् त्वं विराजा सर्वास्त्वा राजन् प्रजसो अक्वयन्तोपसज्जो नमस्यो भवेह त्वां विशो वृणतान् राज्या आयत्वामिमा प्रेषपञ्च देवीः वर्ष्मन् राष्ट्रस्य ककुदिश्रेयस्व ततो न उग्रो विभाज वसूनीम् आप्रद्रावपरमस्य अपरावतस्य वेतेद्याव पृथिवी अच्छत्वायन्त हविनस्तजाता अग्निर्दूतो आजरस्सञ्चारातै जाया पुत्राः सुमनासो भवन्तु बहुं बलिं प्रदीपस्या स उग्रः अश्विनात्वाग्रे मित्रावृणो भाविश्वे देव मरुतस्त्वाक्वयन्तु अथा मनो वसुदेया आयकृणुष्व ततो न उग्रो विभाज वसूनीम् आप्रद्रावपरमस्या अपरावतस्य वेतेद्याव पृथिवी उभे स्ता तदयन् राजा वरुणस्तथा आह स त्वायमः पत्स उपेतमेहिम् इन्द्रेन्द्रमनुष्या परेः तं जिज्ञासावरुणैः संविधानः पथ्या आरेवतेर्बोधा विरूपाः सर्वाः सङ्गत्य परीयस्ते अक्रण्ये तास्त्वा सर्वाः संविधानाः क्वायन्तु समे सुमना आवसेहाम् आयमागन् वर्णमनिर्बले बलेन प्रवृणन् सपत्नान् ओजो देवानां वय ओषाधीनां वर्चासामाजन्वत्वप्रायावन्ने मयि क्षत्रं वर्णमणे मयि धारयताद्रयम् अहं राष्ट्रस्य आभिवर्गे निजो भूयासमुत्तमः नीतधुर्वनस्पतो गुश्चं देवा प्रियं मणिं तमस्मभ्यं सहाजोषा देवादातु भर्तावे सोमस्य पर्णस्तः उग्रमागन्निन्द्रेण दत्तो वरुणेन सृष्टः तं प्रियासं बहुरोचामानो दीर्घायुत्वाय सतसा आरदायाम् आमा आरक्षत्पर्णमणिर्मच्च आरिष्टता आतये यथाहमुत्तरोऽसान्निर्यं न उत संविदाः ये धीवा नोरधकाराः कर्मा रायेमा निशिनाः उपस्थीन् पर्णमक्तुं तुं सर्वान् कृण्वभितो जनान् पर्णो ओषितनोपानस्तयो निर्वीरो वीरेण मया संवत्सरस्य तेजसा तेनाबध्नामि त्वामणे पुमान् पुंसः परे जातोऽस्त्वत्थख्राजिराजधि सहन्तु शत्रून्मामकान्यानहन्वेत्मि ये च माम् ये राजा नो राजकुतः सूताग्रा मण्ड्यस्थजे उपस्थीन् पर्णमक्तुं तुं सर्वान् कृण्वभितो जनान् पर्णो ओषितनोपानस्तयो निर्वीरो वीरेण मया संवत्सरस्य तेजसा तेनाबध्नामि त्वामणे पुमान् पुंसः परे जातोऽस्त्वत्थख्राजिराजधि सहन्तु शत्रून्मामकान्यानहन्वेत्मि ये च माम् तानस्वत्थनिःश्रोणीः शत्रून् वै बाधदो धातः इन्द्रेण रुद्रघ्नामेति मित्रेण वरुणेन च धास्वत्थ निरभाणो अन्तर्माहत्यर्णवेम् एवातान् सर्वान् निर्भङ्धि यानहन्वेत्मि ये च माम् यस्सः मानस्य राजतातः न एवरषभः तेन आस्वत्थत्वया वयं सपत्नान् सहिषेमहि स्नात्वेनान्निर्णोदन्मृत्योपासेरमोक्षैः अश्वत्थशत्रून्मामकान्यानहन्वेत्मि ये च माम् यथा आस्वत्थवानस्पत्यानारोहन् कृणुषेधारान् एवा मे शत्रोर्मूर्धानं विश्वग्भिन्धि सहस्वजाम् ते धराञ्च प्रप्लावन्तान् छन्नानौरेव बन्धानात् ते धराञ्च प्रप्लावन्तान् छन्नानौरेव बन्धानात् न वै बाधप्राणुत्तानां पुनारस्य निवर्तानं प्रेणान्नदे मनसा प्रचित्ते नोत ब्रह्माणः प्रेणान् वृक्षस्य च खाया स्वद्धश्चानदामहे
हरिणश्चारगुष्ठदोधि शीर्षणे भेषजं सक्षे त्रियं विषाणाया विटोचैनामनेन सत् अनुत्वा हरिणो वृषा पद्भिश्चतुर्भिरक्रमेत् विषाणे विश्वागुष्पदं ददस्य क्षेत्रियं हृदि अदो यदा वरोचा ते चतुष्पक्षमिवच्छदिः तेन ते सर्वं क्षेत्रियमङ्गेभ्यो नाशयामसि अमूये दिवि सुभगे विधृतो नाम ताराके वृक्षेत्रियस्यामुञ्चदामधमं वासामुत्तमम् आप इद्वावो भेषजेरापो अमी भजातानीः आपो विश्वस्य भेषजेस्तास्त्वा आमुञ्चन्तु क्षेत्रियात् यदा आसुते क्रियमाणायाः क्षेत्रियत्वा आव्यानसे वेदाहं तस्या भेषजं क्षेत्रियं न आशयामि त्वत् अपवासे नक्षत्राणामपवास उषसा मुताम् अपास्मत्सर्वं दुर्भूतमपक्षेत्रियमृच्छत् आयातुमित्रभिः कल्पामानस्तं वेशयन् पृथिवीमुस्त्रियाभिः अधास्मभ्यं वरुणो वायुरग्निर्बृहद्रास्तं तं वेद्यं दधातु धाता रातिस्सावितेन्दूषन्तां प्रजापातिर्निधिपातिर्नो अग्निः त्वष्टा विष्णुप्रजया आसंडराणो यजामानाय द्रवेण दधातु प्रणाभस्तपृथिवीभिन्धि आयातमित्रार्धभिः कल्पामानस्तं वेशयन् पृथिवीमुस्त्रियाभिः अधात्मभ्यं वरुणो वायुरग्निर्बृहद्राष्ट्रं तं वेश्यं दधातु धाता रातिस्सावितेन्दूषन्तामिन्द्रस्त्वष्टा प्रतिहर्यन्तु मे वचाः हुवे देवे मदेतिं सूरापुत्रां तु जातानां मध्यमे स्थाय धातानि हुवे सोमं तवितारण्यमोभिर्विश्वानादित्याम् अहमुत्तरत्वे अयमग्निर्देदाय दीर्घमेव जातैरिद्धो प्रातिब्रुवद्भिः इहेदाता धनपरोगामाथेर्यो गोपापुष्टपतिर्भा आजाद् अस्मै कामाजोपाकामिनीर्विश्वे एवो देवा उपसञ्जन्तु संवोमनां च संभ्रतादमाकूतीर्णमामसि अमीये विव्रातास्थनतान् वस्तन्नामयामसि अहङ्गृह्णा विमना सामनां सममा चित्तमनो चित्तेभिरेतां मम वसे एटुहृदायानमकृणामि मम यातमनो मा न एतां कर्षभस्य विषभस्य जो पिता पृथिवी स्तथा कृणता पुनः अश्लेट्माणो अधारयन् तथा तन्मनो न कृतं कृणोमि वध्रविष्कन्धं मुष्टापरहो गवामिव विसङ्गे सूत्रे कृगालं तदा बद्धन्ति वेधसाः श्रवस्यं चुष्पं कापवं भद्रं कृण्वन्तु बन्धुराः येन आश्रवस्य वश्चराथ देवा एवासुरमाजया सुनां कपिरे वदोषाणो बन्धुरा कापवस्या च स्नेहित्वा भत्स्यामि दोषयिष्यामि काभवम् उदासवोरथा आयवसपथे एभिस्सरिष्यथा एकाशतं विष्कन्धानि विष्ठिता पृथिवीमनो तेषां त्वामग्र उज्जाहृर्मणिं विष्कन्धदोषाणं प्रथमा हविजो वासदाधेनुरा भवद्यमे सा न पयस्वती दुहामुत्तरामुत्तरां समां यां देवा प्राजनन्दं जरात्रिं धेनुमुपायतीं संवत्सरस्य पत्नी सानो अस्तु सुमङ्गली संवत्सरस्य प्रतिमां यान्त्वा आरात्युपास्माहे सा न आयुष्पदीं प्रजां रायस्फोटेन संसृजं ततोऽन्यजरतु सा न आयुष्पदीं प्रजां रायस्फोटेन संसृजं इयमेव ताया प्राथमाव्योच्छादास्तुता राजतरति प्रविष्टा महान्तो अस्यां महिमानो अन्तर्वधूर्जिगाय न भगज्जनित्री वानस्पत्याग्रावानो घोटाभिकृतविष्णुन्वन्त परिवत्सरेणम् एका आस्ते प्रजस्वीरा वयं स्याम पतायोरजीणाम् इडा आजास्पदं घृतवत्सरस्वतीदं पितॄणां हविरास्याहं यत् इमानि उदिता सन्तामानि तेभिर्वयं मधुमन्तस्याम इडा आयास्पदं घृतवत्सरे कृपञ्जाता वेदप्रति हव्याग्रूभायां ये ग्राम्या पशवो विस्तरो उपास्तेषां तप्तानां मयिरन्तिरस्तु आमा पुष्टे जपोटे जरात्रे देवानां समदोऽस्यामां पूर्णादर्वे परा आपतसुपूर्णा पुनरापातां सर्वान् यज्ञान् सम्भुञ्जते नमोर्जन्न आभाराम् आयमागन् संवत्सरपतेरेकाष्टकेतवां सा न आयुष्पदीं प्रजान् रायस्फोटेन संसृजां
ऋतोऽन्याजऋतुपतेनार्तवानतः आयनान् समा संवत्सरान् मातान् भूतस्य पदाये आर्तभ्यष्ट्वार्तवेभ्यो माद्भ्यस्संवत्सरेभ्यः धात्रे विधात्रे समृद्धे भूतस्य पताये इडाया जुह्वातो वयं देवान् घृतवाताये ग्रहाणलभ्युतो वयं संवेशेमोपगो मातः एकाष्टकातपासादप्यमानाजजानगर्भं महिमानमिन्द्रं तेना देवाब्जातहन्तशत्रून् हन्तादस्यो नामभवत्सचीपतेः इन्द्रापुत्रे सोमापुत्रे दुहिताज प्रजापातेः कामानस्माकं पूरय प्रतिगृह्णाहि नो हविः मुञ्चामित्वा हविता देवानायकमज्ञातयक्ष्मातुतरा आजयक्ष्माते ग्राहिर्जग्राहयज्जेजते एनन्तस्या इन्द्राग्नि प्रमो मुक्तमेनं यदीक्षिता यजदे वापरे एतो यदि मृत्योरन्त्यगन्ने एत एवां तमाहारामिनिरुदोदेर्पस्थादस्मार्धमेनं सदसा आरदाय सहस्राक्षेण शतवेर्येण सदायोटा हविटाः आर्षमेणम् इन्द्रो यथे एनन्दरधो न यात्यति विश्वस्य दुरितस्य पारं सदन्ते एव सर्गो वर्धमानोत्तिष्ठे गोपादिपावन्तः आयुर्जित्ते अतिहितं पराचैरापानप्राणपुनरादावेदाम् अग्निष्टदाः अन्निरुडोदैर्पस्थात् तदात्मनि पुनराम् सदन्ते एव सर्गो वर्धमानोऽग्निष्ठे गोपाम् सदन्ते एव सर्वतो वर्धमान सदं हे एवन्तान् सदमो वसन्तान् हविटाः आर्षमेणम् इन्द्रो यथे सदन्ते सदन्त इन्द्रो अग्निस्साविता बृहस्पतिस्तदायोटां हविटाः आर्षमेणम् प्रवेशतं प्राणापानावनड्वाः विवव्रजं व्याहाण्ययन्तु मृत्युभोजानाहुरिताराञ्छतम् इहेवस्तं प्राणापानो माप इहेवस्तं प्राणापानौ मापागातमितो युवं शरीरमस्यांगानि जरसे एव हतं पुनः जराये त्वापरे ददामि जराये निधूवामि त्वां जरात्वा भद्राणे स्तव्याहान्ययन्तु मृत्युभोजानाहुरिताराञ्छदम् अभित्वा आजरिमाहि दगामुक्षणामि वरज्वा यस्त्वा मृत्युरभ्यधत्तजायमानं सुपासय तन्ते सत्यस्य हस्ताभ्यामुदा मुञ्चत बृहस्पतिः इहैव ध्रुवान्यमेनो मृतालाङ्क्षेमे तिष्ठाति घृतमुक्षमाण तान् त्वा आचाले सर्वा वीरास्वीरा अरिष्टवीरा उपसञ्चारेव एव ध्रुवा प्रतिष्ठशाले स्वावति गोमाति सूनृतावति ऊर्जस्वति घृतवाति पयस्वच्चुच्छ्रायस्व महतेजो भगाय धरुण्याजाले बृहच्छन्दा पूतिधान्य आत्वा वत्सोगामेदा कुमार आधेनवस्थायमा स्पन्दमानाः इमां जालां सविता वायुरिन्द्रो बृहस्पतिर्निमेनोतु प्रजानन् उक्षन्तोद्गामनुतो कृतेन भगो नो राजानकृषन्तानोतु मानस्य पत्नीशरणास्योना देवे देवेभिर्निमितास्यग्रे तृणं वसाना सुमना असस्तुमधात्मभ्यं सह वेरन्रैन्दाः अर्धेन स्थूणामधीरोहवं सोग्रो विराजन्नपावृङ्क्षशत्रून् माते एर्षण्णपसत्तारो गृहाणां जाले सदन्ते एवं सरदः सर्वा वीराः एमाङ्को मारस्तरुण वत्सो जगातः एमां पारिस्तुत कुम्भ आदध्नः कलसे रघुः पूर्णन्नारप्रभार कुम्भमेतं घृतस्य धारामृतेन सम्भृताम् इमां पात्रोनमृतेन समन्धेष्टापूर्तमभिरक्षात्येनाम् इमा आपप्रभारां यक्ष्मनाचानेः गृहाणवप्रसेदां यमृतेन सहाग्निना यदः सम्प्रयतेरहावनादताहते तस्मादानद्योः नामस्तदावो नाम आनन्दवः यत्प्रेटेतावरोणेन तात्सेभं समवल्गतां तदा आप्नोदिन्द्रो वोहितेस्तस्मादापो अनुष्ठनम् अपकामं स्यन्दामाना अवे वरदवोहिकम् इन्द्रो अवस्यक्तेभिर्देवेस्तस्माद्वारनामवोहितम् एको वो देवोऽप्यातिष्ठत्स्यन्दामाना यथावसम् उदानुषिर्महेरिति तस्मादुदकमुच्यते आपो भद्रा कृतमिदाप आदरग्निनोमो बिभ्रत्याप इत्ताः
तीव्रोरजो मधुवृजामरङ्गमाम प्राणेन सह वर्चासागमेते आदित्पश्याम्यतवा ऋणोऽन्यामाघोषो गच्छति वाङ्मासां मन्ये भेजानो अमृतस्ततर्हिरण्यवर्णाद्रोपिञ्जतावाह इदं वा आपो हृदायमयं मत्सरोतावरेः इहेत्थमेतादिक्वर्हिर्यत्रेदं वेशयामि वः संभो गोष्ठेन चटदासं धैया संसुभूत्याम् अहर्जातस्तयन्नामतेन संसृजामसे संवत्सरित्वर्यमासं पोषादं बृहस्पतेः समिन्द्रो योधानञ्जयोमये पुष्यत यद्वसु संजग्माना अभिभुटेरस्मिन् गोष्ठे कारीटनेः बिभ्राते सौम्यं मध्वानमेवा उपेतानां हेगा आवयेतानेहोदके एव पुष्यताम् इहेवोत प्रजा आयध्वं मये संज्ञानमस्तु वः शिवो वो गोष्ठो भावतदारदा के एव पुष्यताम् इहेवोत प्रजा आयध्वं मया वस्तं सृजामसे मया गावो गोपातनासजध्वमयं वो गोष्ठा यह वोढयिष्णुः रायस्फोटेन बहुला भवन्तेर्जीवा जीवन्ति रूपावस्सदेम इन्द्रामहं वणिजं चोदयामि धन ऐतु पर एतानो अस्तु नुदन्नरादिपन्थिनं मृगत ईशानो धरदा अस्तु मह्यं ये पन्थानो बहवो देवयाना अन्तराद्या वा पृथिवी सञ्चरन्ति ते मासन्तां पयसा कृतेन यथा क्रीत्वा धनामाहराणि युद्धेन अग्निक्षमान् कृतेन जुहोमि हव्यन्तरासे बलायां यावदेते ब्रह्माणा वन्दामान इमान् धियं तदधेयाय देवीम् इमामग्ने शरणं विमृटो नोजमध्वान मगामधूरं शरणो अस्तु प्रपणो विक्रयश्च प्रतिफलफलिनं मा कृणोतु इदं हव्यं तं विधानो दूरेदां शरणो अस्तु रथमुत्थीतञ्जां येन धनेन प्रपणं चरामि धनेन देवाधनामिच्छमानः तस्मिन् म इन्द्रो च मादाधातु प्रजापातस्तविता सोमो अग्निः उपत्वा नमासा वयं होतर्वैश्वानरस्तुमः तन प्रजा स्वात्मसुगोषु प्राणेषु जागृहि विश्वाहा ते सदमिद्भारे मा स्वा एव तिष्ठा ते जातवेदः रायस्फोटेन समिटामदन्तो माते अग्ने प्रतिवेशारिषाम ॐ भ्रातरग्निं भ्रातरिन्द्रं हवामहे प्रातर्मित्रावरोण प्रातरश्विना प्रातर्भगं पूषणं ब्रह्माणस्पतिं प्रातः सोमामुतरुद्रं हवामहे प्रातर्जितं भगामुग्रं हवामहे वयं पुत्रमदेतेर्यो विधर्ताम् आध्रश्चिद्यं मन्यामानस्तरश्चिद्राजा चिद्यं भगं भक्षेत्याह भगप्रणेतर्भगसत्याराधो भगेमान्धियमुदा वातदन्नः भगप्रणो जनयगोभिरस्वैर्भगप्रणृभिर्नृवन्तस्याम उतेदानीं भगावन्तस्यामोतप्रापित्व उत मध्ये अह्नाम् उतोदीतो मघवन् सूर्यस्य वयं देवानां सुमतो स्याम भगा एव भगावाम् अस्तु देवस्तेन वयं भगावन्तस्याम तन्वा भग सर्व इज्जो हवेमि स नो भगपुर एताभावेह समद्धरा योजसो नमन्तदधिक्रावे वसुचाये पदाय अर्वातेनं वासुविदं भगं मेरधामिवाश्वा वाजिन आवाहन्तु अश्वा आवतेर्गोमातेर्न उषासो वीरवाते सदा मुच्छन्तु भद्राः धृदन्दुहाना विश्वनप्रवेना योऽयं पादस्वस्तिभिः सदा नः धीरा इञ्जन् कवयो जुगावितन्वते पृथक् धीरा देवेटो संनजो विराजसृष्टिस्तभारा असन्नो नेदेयित्शृण्यः पक्वमायावत् लाङ्गालम्पे वीरवत्सुसेवं सोमसत्सारु उदिद्वापतुकामविं प्रस्थावत्रथवाहानं पीवारेञ्च प्रफर्यम् इन्द्रस्येतां निगृह्णाततां पूजाभिरक्षतु तानपयस्वती दुहामुत्तरामुत्तरां समां सुनं सुफालावितो दन्तुभूमिं सुनङ्कीना सा अनूयन्तु वाहान् सुना आसीरा हविषातोषामानादपिप्पला ओटाधिकर्तमस्मै सुनं वाहा सुनन्नरः सुनङ्क्रोशतलाङ्गालं सुनं वारत्रावध्यन्तां सुनमस्त्रा
मुदिङ्गज सुनासीरेहस्मा मेदुषेत्थां यद्दिव्यचक्रधुप्पयस्ते नेमामुपासिञ्चतम् सीते वन्दामहे त्वार्वाचे सुभगे भव घृतेन सीता मधुना समक्ता विश्वैर्देवैरणो मता मरुद्भिः सा नः सीतेपजा साभ्या वा वृत्सोर्जस्त्वते घृतवत् पिन्वामानाम् इमां खानां योटाथिं विरुधां बलावत्तमां यया सपत्नीं बाधाते यया संविन्दते पतिम् उत्तानपर्णे च भाग्ये देवादूते सहस्वते सपत्नीं मे पराणुदपतिं मे केवालङ्कृधे न हि ते नामा जग्राहनो अस्मिन् रामसे पतौ परामेव पारावतं सपत्नीं गमयामसे उत्तराहमुत्तर उत्तरेदुत्तराभ्यः अधः सपत्नी याममाधारासाधाराभ्यः अहमस्मृतः मानाथो त्वमाससा सहिः उभे सहस्वते भूत्वा सपत्नीं मे सहावहे अभिते एधां सह मानामुपाते थां तहि ईयसे मामनुप्रते मनो वत्सं गौरीवधावतु पथा वारीवधावतु संसीतम् इदं ब्रह्म संसीतं वीर्याकम्बलं संसेदं क्षत्रमजरामस्तु जिष्णुर्येटामस्मि पुरोहितः तमहमेटां राष्ट्रं स्यामि समोजो वीर्याकम्बलं वृष्यामि शत्रूणां बाहूननेन हविषाहं नीचे पच्यन्तामधारे भवन्तु येन सूर्यं मघवानं प्रतन्यान् क्षणामि ब्रह्माणामित्रारुण्णायामि स्वानहं तीक्ष्णीयां च परशोरग्नेस्तीक्ष्णतारा उत इन्द्रस्य वज्रात् तीक्ष्णीयां सोजेटामस्मि पुरोहितः एतामहमायोधासं स्याम् एतां राष्ट्रं सुवीरं वर्धयामि एतां क्षत्रमजरामस्तु जिष्णुर्येतामस्मि एतां क्षत्रमजरामस्तु जिष्णुवे एतां चित्तं विश्वे एवन्तु देवाः उद्धर्षन्तां मघवन्वाजे नान्यद्वीराणां जजातामेतु घोषाः पृथग्घोषावलुलयक्केतुमन्त उदीरतां देवा ज्येष्ठामरुतो यन्तु सेनायां प्रेता जयाता नर उग्रावस्सन्तु बाहवाः तीक्ष्णेनावो बलधन्वनोतोग्रायोधानबलानुग्रवाहवः अवासृष्टा परा आपतसरौ ये ब्रह्मा संसृते जयामित्रान् प्रपद्यस्व जिष्टेनां वरं वरं मामीनां मोच्छीकश्चन अयन्ते यो निरृत्तजोतो जातो अरोचथाः तञ्जानन्नग्न आरोघाधानो वर्धयारयम् अग्ने अच्छा आवदेहनः प्रत्यङ्नः सुमना भव प्रणो यच्छवितां पते धनदा आसिनस्त्वं प्रणो यच्छत्वर्यमा प्रभगः प्रबृहस्पतिः प्रदेवे प्रदसोन्नता आरेन्देवी दाधातु मे सोमन् राजा नमवासे ज्ञिङ्गेर्भिर्हवामहे आदित्यं विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिं तन्नो अग्ने अग्निभिर्ब्रह्मा यज्ञं च वर्धय तन्नो अग्ने अग्निभिर्ब्रह्मा यज्ञं च वर्धय तन्नो देवदाता वैरयिन्दानाय चोदयाम् इन्द्रवायो बुभा वेह स्वः वेहः वामहे यथा नः सर्व इज्जनः सङ्गत्यां सुमना असद्दाना कामश्च नो भुवात् अर्यमाणं बृहस्पतिमिन्द्रं दानाय चोदयाम् वातं विष्णुं सरस्वतीं सुविदारं च वाजिनं वाजस्सनुप्रासवे मातरं महीमदे तन्नाम वचा साकरामहे वाजस्सनुप्रासवे तम्बा भुवि मे च विश्वा भुवानान्यन्तः उदाजत् सत्तन्तापयत् प्रजारण्डैञ्जानः सर्वावीरं नियच्छ दुःख्रां मे पञ्चप्रदिशो दुःख्रामुर्वेर्याधा बलं प्रापेयं दर्भ आकुतेर्मना चाहृदा येन च गोसनिं वाचामुदेयं वर्चासा माभ्युदेः आरुन्धां सर्वतो वायुस्त्वष्टापोषं दधातु मे स्वाहा
ये अग्नयो अप्स्वाहा अंतर्ये वृत्ते ये पुरुषे ये अस्मासु य आविवेजोटाधीर्यो वनस्पतिंस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् यस्सोमे अन्तर्योगोष्वन्तर्य आविष्टो वयस्यो मृगेषु य आविवेशद्विपदो यश्चतुष्पदस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् य इन्द्रेण सरथं जाति देवो वैश्वानर उत विश्वधाव्याः यं जोहावे विमृदानादतातहिं देभ्यो अग्निभ्यो हुतमस्त्वेतत् ये देव्यो देवो विश्वाद्यमुकामा माहुर्यन् दातारं प्रतिगृह्णन्त माहुः योधीरश्चक्रपारिपुरदाभ्यस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् यं त्वाहोदारम्मनादापितं विदुस्त्रयोदश भौवनाः पञ्चमानवाः वर्चोधते यजते सुन्दतावतेतेभ्यो अग्निभ्यो हुतमस्त्वेतत् दिवं पृथिवीमन्वन्तरिक्षं ये विद्युता मनुसञ्चरन्ति ये दिक्ष्वान्तस्तेभ्यो अग्निभ्यो हुतमस्त्वेतत् हिरण्यपानं च वेदारमिन्द्रं वरुणं मित्रमग्निं विश्वान् देवानङ्गीरसो हवामः इमं क्रव्यादं समयन्त्वग्निं शान्तो अग्निक्रव्याच्छान्तपूरुषरेषाणः अधो यो विश्वधाव्यास्तिङ्क्रव्यादामसे चमन् ये पर्वताः सोमा पृष्ठा आपा उत्ताना सीवारीः आदग्निस्ते ये पर्वतः सोमा पृष्ठा आपा उत्ताना सीवारीः वातः पर्जन्य आदग्निस्ते क्रव्यादा मसी समन्ने हस्तिवर्चतं प्रार्थतां बृहद्यसो आदित्याय तन्वः सम्बभूव तत्सर्वेदमाधुर्मक्ष्यामेतद्विश्वे देवा अदितिः सजोषाः मित्रश्च वरुणश्चेन्द्रो रुद्रश्चेतत् देवासो विश्वधाय सस्ते माञ्जन्तु वर्चासां येना हस्ते वर्चासा सम्बभूव येन राजा मनुष्येष्वप्स्वा अन्तः येन हस्ते वर्चासा सम्बभूव येन राजा मनुष्येष्वा अन्तः येन देवा देवतामग्र आयन्ते नमा मध्यवर्चसाग्ने वर्चस्विनं कृणु हस्तिवर्चसं प्रार्थतां बृहद्यतो आदित्याय तन्वः सम्बभूव तत्सर्वेदमाधुर्मक्ष्यामेतद्विश्वे देवा अदितिः सजोषाः मित्रश्च वरुणश्चेन्द्रो रुद्रश्चेतत् देवासो विश्वधाय सस्ते माञ्जन्तु वर्चासां येन हस्ते वर्चासा सम्बभूव येन राजा मनुष्येष्वप्स्वा अन्तः येन देवा देवतामग्र आयन्ते नमां येन देवा देवतामग्र आयन्ते नमा मध्यवर्चसाग्ने वर्चस्विनं कृणु यत्ते वर्चो जातवेदो बृहद्भावत्याहुतेः यावत् सूर्यस्य वर्चा आसुरश्च च हस्मिनाः तावन्मे अश्विना वर्च आधत्तां पुष्कारसृजां यावच्चतस्रप्रेषश्चक्षुर्यावत् समश्नुते तावत् समयत्विन्द्रियं मयि तद्धस्तिवर्चितं हस्ति मृगाणां जगदामतिष्ठावान् बभूवहि तस्य भगे एन वर्चासाभिषञ्चामीमामहम् एनावेहद्बभूवीथ नासजामासीतात्वते इदं तदन्यत्तत्वदपादूरे निदध्वदे आतेजो निङ्गर्भा एतुपमान् बाणाविवेशुधिम् आवीरोऽत्र जायतां पुत्रस्ते ददामास्यः पुमान् पुत्रो जायते पुमान् सम्पुत्रं जानयतं पुमाननो जायतां भवादपुत्राणां माता जातानां जनयाश्च जाने यानि भद्राणि बीजान् ऋषभा जनयन्ति च दिवश्चां शृणोमि ते प्राजापत्यमायोनिं गर्भा एतते विन्दस्वत्वं पुत्रं नारि यस्तभ्यं समसच्छमुतस्मै त्वं भवां यासाञ्जो पिता पृथिवी माता सा पुत्रो मूलं वीरुधां बभूव तास्त्वा पुत्रविद्या आयते विप्रावन्तोटाधयः पयस्वतेरोटाधय पयस्वन्मामकं वचाः अथो पयस्वते नामाभारे हंसाहस्रतः वेदाहं पयस्वन्तं चकार धान्यं बहु संभृत्वा नमयो देवस्तं वयं हावामहे यो यो अयज्वनो गृहे इमाया पञ्चप्रदिशो इमाया पञ्चप्रदिशो मानवे पञ्चकृष्णजाः पृष्ठे चापं नदेरे वेहस्पादं समावाह उदुत्सं सतधारं सहस्राधारमक्षेदं
एवास्माकेतं धान्यं सहस्राधारमक्षेदं शताहस्तसमाहार सहस्रहस्तसङ्केर कृतस्य कार्यस्तचेहस्पातं समावाह विश्रोमात्रा गन्धर्वाणां चतस्रो गृहपत्न्याः तासां यास्फादमत्तामादया विमोचामदे उपोहश्च समोहश्च क्षत्तार उपोहश्च समोहश्च क्षत्तारो ते प्रजापते ताविहवाहतां स्फातं बहुं भूमान मक्षीदम् उत्तरस्थोत्तोदमाद्रोधास्तया ने स्वे इटुक्कामस्तया भीमादया विद्यामित्वा हृदि आधिपर्णां कामाजल्या विषं सङ्कल्पकल्मलां तां सुदन्नतां कृत्वा कामो विद्यदत्त्वा हृदि आधिपर्णां कामाजल्यामिषं सङ्कल्पकल्मलां तां सुदन्नतां कृत्वा कामो विद्युदत्त्वा हृदि या प्लीहानं चोटयाति कामस्येषस्तु सन्नतां प्राचीनावक्षाव्यो राजुष्कास्य प्राचीनावक्षाव्यो तया विद्यामित्वा हृदि शुचा विद्याव्यो रेजुष्कास्याभिदप्रमं विदुन्नमन्यकेवाले प्रियभाजन्यनो व्रतम् आजामित्वाजन्यपरे मातरथो पितुः यथा मम क्रतापसो मम चित्तमुपायासे व्यस्ये मित्रावरणो हृदश्चित्तान्यस्थितम् अधे नाम कृतं कृत्वा ममैव क्रोणतं वसे ये हेस्यांस्थ प्राच्यान्तते ये हेस्यांस्थ प्राच्यान्तते तयो नाम देवास्ते राम्बो अग्निरेटावः तेनो मनोहतेनोऽधिब्रूत तेभ्यो स्वाहा ये हेस्यांस्थ दक्षिणायां दिस्या विश्वो नाम देवास्ते राम्बकाम इडावः तेनो मनोहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यांस्थ प्रतीच्यां दशमे राजा नाम देवास्तेनाम्बो देनाम्ब आप इषावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यां स्तोदीच्छां प्रविध्यन्तो नाम देवास्तेनाम्बो वाद इषावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यां स्तध्रुवायां दशनीलिम्बा नाम देवास्तेनाम्ब ओडाधीरिडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा ये हेस्यां ध्रुवायां दशनिलिम्बा नाम देवास्तेनाम्ब ओडाधीरिडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो भो नमस्तेभ्यो वस्वाहा ये हेस्यां स्तोर्ध्वायां दिश्यवस्पन्तो नाम देवास्तेनाम्ब बृहस्पतिरिडावः तेनो मृणहतेनोऽधिब्रूत तेभ्यो वर्मस्तेभ्यो वस्वाहा प्राचीनधिपतिरचतो रक्षतादित्या इडावः तेभ्यो नमोधिपतिभ्यो नमो रक्षतृभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः दक्षिणादिगिन्द्रोऽधिपतिस्तरश्च राजे रक्षिता पितर इडावः तेभ्यो नमोधिपतिभ्यो नमो रक्षतृभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः प्रजेदिक्पुरुणोधिपतिप्रदागो रक्षतान्नमिडावः तेभ्यो नमोधिपतिभ्यो नमो रक्षतृभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः उदीदिक्सोमोधिपतिस्पदो रक्षता च निरिडावः तेभ्यो नमोधिपतिभ्यो नमो रक्षतृभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं वयं विष्णुस्तं भोजम्भे दद्मः ध्रुवादिष्टुरधिपति कल्याणग्रीवो रक्षिता वीर्ध इडावः तेभ्यो नमोधिपतिभ्यो नमो रक्षतृभ्यो नम इडभ्यो नम एभ्योऽस्तु यो होस्मान्वेष्टि यं विष्णुस्तं भोजम्भे दद्मः ऊर्ध्वादिग्बृहस्पति रथीपतिस्वित्रो रक्षिता वर्णमिडावः तेभ्यो नमोधिपतिभ्यो नमो रक्षतृभ्यो नम इडभ्यो नम येभ्योऽस्तु सङ्कल्पमानं प्रकल्पमानमुपक्लुप्तं क्लुप्तं त्रयोवसी आयत् सम्भूतं भूतं चित्रकेतुप्रभानाभान्
సంభాజ్యోతిష్మాగస్తేజస్వానాథభగ్స్తపన్నభితపన్నే రోచనో రోచమానः శోభనः శోభమానः కళ్యాణः. జయలక్ష్మీ వరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా పాలజల నిధిలోని పసనైన మీగడా పాలజల నిధిలోని పసనైన మీగడా పాలజల నిధిలోని పసనైన మీగడా మేలిమి తామిరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడా మేలిమి తామిరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవమ్మా ఏలేవు లోకములు మమ్మేలవమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా చందురుతోడ పుట్టిన సంపదల మెరుగవు కందువ బ్రహ్మల కాచే కల్పవల్లివో చందురుతోడ పుట్టిన సంపదల మెరుగవో కందువ బ్రహ్మల కాచే కల్పవల్లివో అందిన గోవిందునికి అండని తోడు నీడై అందిన గోవిందునికి అండని తోడు నీడై ఉండానవు మా
पान्नोपादस्यते कैदं कस्मादात् कामः काम आयादात् कामो दाता काम प्रतिगृहीता कामस्तमुद्रमा विवेश कामेन त्वा प्रतिगृह्णामि कामैतत्ते भूमिष्ठा प्रतिगृह्णातन्तरिक्षमिदं महतो महाप्राणेनमात्मनामा प्रजा प्रतिगृह्य विराधिते सहृदयं सामनस्यम् ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।